ओम श्रीगुरुभ्यो नमः। हरिः ओम्। पराकक्षायाम् अस्माभिः संसर्गविधया कर्तुः भानं न भवति इत्यंशः दृष्टः। इदानीं तत्र कर्तरिलक्षणा या स्वीक्रियते तत्र तात्पर्यग्राहकं किम् इति विचारः स्तूयते। लक्षणायां तात्पर्यग्राहककथनं न च क्वचिदपि शक्तिमात्रजन्यशाब्दबोधाभावे तस्यैव पदस्य अर्थान्तरलक्षकत्वसम्भवः इत्यत्र प्रमाणमस्ति। एवं प्रश्नः। शक्तिमात्रजन्यशाब्दबोधः क्वचिदपेक्षते। यथा इदानीं गङ्गायां घोषः इत्यत्र गङ्गाशब्दस्य तीरे लक्षणा अस्ति। परन्तु गङ्गायां मत्स्यः इत्यस्मिन् स्थले तु शक्तिमात्रजन्यशाब्दबोधः वर्तते। गङ्गायां मत्स्यः इत्यत्र नद्याः एव विषयत्वं वर्तते इति कृत्वा शक्तिमात्रजन्यशाब्दबोधः तत्र अस्ति इति कृत्वा गङ्गायां घोषः इत्यस्मिन् स्थले गङ्गाशब्दस्य लक्षणया तीरम् इत्यर्थः स्वीकर्तुं शक्यते। नाम शक्तिमात्रजन्यशाब्दबोधः क्वचित् प्रसिद्धः गङ्गायां मत्स्यः इत्यादौ। अतः अन्यस्मिन् स्थले तादृशः यः शक्तिमात्रजन्यशाब्दबोधः नाम अर्थः बाधितः अस्ति इति कृत्वा लक्षणया अपरः अर्थः स्वीक्रियते इति युज्यते। प्रकृतस्थले तथा नास्ति। प्रकृतस्थले नाम आख्यातस्य क्वचिदपि शक्तिमात्रजन्यशाब्दबोधः कृतिमात्रविषयकशाब्दबोधः इति तु नास्ति। यतोहि तत्र सर्वत्र कर्तरिप्रयोगे कर्ता लक्ष्यते एव। कर्तारं अलक्षयित्वैव कृतिमात्रं बुध्यते इति स्थितिर्नास्ति। कर्मणि प्रयोगे कर्म अस्ति। कर्ता नास्ति चेदपि कर्म अस्ति। अतः एवं भावे प्रयोगे च भावे अस्ति। अतः तत्र क्वचित् कर्ता वा कर्म वा भावः लक्ष्यते एव। अतः शक्तिमात्रजन्यशाब्दबोधः कृतिमात्रविषयकशाब्दबोधः। कृतिमात्रविषयकः नाम आख्यातेन कृतिमात्रं बुध्यते। कृतिमात्रमित्यनेन कर्तादिकं वार्यते। कृतिः एकत्वं कालः इत्यादिकमेव बुध्यते। शक्यार्थः एव बुध्यते, लक्ष्यार्थः न बुध्यते इति स्थलमेव नास्ति। अतः तत्र अर्थान्तरलक्षकत्वं कथं स्वीकर्तुं शक्यते इति शङ्का। क्वचिदपि शक्तिमात्रजन्यशाब्दबोधः एव नास्ति। अतः तस्यैव पदस्य आख्यातस्य अर्थान्तरलक्षकत्व असम्भवः इति कृत्वा अस्मात् शाब्दबोधः नास्ति तादृशः। अतः अर्थान्तरलक्षकत्वमेव न सम्भवति किल इति प्रश्नः। तत्र उच्यते मुख्यार्थ असम्भवस्य इव अर्थान्तरबोध अनुपपत्तेरपि लाघवतर्कसहकृतायाः लक्षणातात्पर्यग्राहकत्वात्। यथा मुख्यार्थ असम्भवः लक्षणातात्पर्यग्राहकः भवति, तद्वत् अर्थान्तरबोध अनुपपत्तेरपि लाघवतर्कसहकृतायाः लक्षणातात्पर्यग्राहकत्वं स्वीकर्तुं शक्यते। मुख्यार्थ असम्भवः अयं लक्षणतात्पर्यग्राहकः भवति। यथा गङ्गायां घोषः इत्येवं तत्र मुख्यार्थः नाम शक्यार्थः। शक्यार्थः न घटते। तत्र गङ्गायां घोषः इत्यत्र शक्यार्थः यदि स्वीक्रियते तर्हि अन्वयः नोपपद्यते, तात्पर्यं वा नोपपद्यते। अतः मुख्यार्थस्य तत्र बाधः अस्ति इति कृत्वा अन्वयः असम्भावितः अस्ति इति मुख्यार्थ असम्भवः अस्ति इति कृत्वा लक्षणतात्पर्यग्राहकत्वं मुख्यार्थ असम्भवस्य स्वीक्रियते। अतः गङ्गाशब्दस्य तीरे लक्षण इत्यादि स्वीक्रियते। तद्वत् अर्थान्तरबोध अनुपपत्तेरपि लाघवतर्कसहकृतायाः लाघवतर्कसहकृता या अर्थान्तरबोध अनुपपत्तिः सापि अत्र इदानीं लक्षणतात्पर्यग्राहिका इति एवं स्वीकर्तुं शक्यते। इदानीम् अर्थान्तरबोध अनुपपत्तिः नाम कथम् इति चेत् एवमुच्यते। तत्र पचति इत्यादिषु स्थलेषु कीदृशः पचति इत्येवं रूपेण विशेषतः तत्र प्रश्नः भवति इत्येवं पूर्वं निरूपितमासीत्। तादृश अर्थान्तरबोधः नाम धर्मिबोधः तत्र जायते। कीदृशः पचति इत्येवं प्रश्नः विशेषपरः कर्तृविशेषपरः अस्ति। कर्तृसामान्यज्ञानं पूर्वं जातं चेदेव कर्तृविशेषविषयिणी जिज्ञासा उदेति। अतः कर्तृसामान्यविषयक अर्थान्तरं नाम धर्मिज्ञानं, धर्मीत्यर्थः। तादृशधर्मिबोधः
अनुपपत्तिरस्ति। यदि तत्र कर्ता न लक्ष्यते तर्हि धर्मीरूप अर्थान्तरबोध अनुपपत्तिरस्ति। पचतीत्येतावन्मात्रेण कीदृशः पचति इति प्रश्नः यस्मादुदेति तस्मात् तत्र धर्मिबोधः अवश्यं जातः इति वक्तव्यम्। यदि कर्तरिलक्षणा न स्वीक्रियते अर्थान्तरबोध धर्मिबोध अनुपपत्तिः इति अस्ति। यथा तात्पर्य अनुपपत्तिरस्ति तद्वत् अर्थान्तरबोध अनुपपत्तिः अपि तत्र किं भवति तात्पर्यग्राहिका भवति, लक्षणायाः तात्पर्यग्राहिका भवति। सा च पुनः कीदृशी लाघवतर्कसहकृता। किमर्थं लाघवतर्कसहकृता इति वक्तव्यम् इति चेत् तत्र वह्निर्नव इति वाक्यं पर्वतः वह्निमान् नव इति वाक्यं भवतु। पर्वतः वह्निमान् नव इति वाक्यम् अस्माद्वाक्यात् संशयः जायते। तर्हि अत्र एतस्माद्वाक्यात् संशय नाम विरोधरूप अर्थान्तरबोध अनुपपत्तिरस्ति इति कृत्वा अत्र विरोधः ताब्दबोधे विषयः इति स्वीक्रियते वा इति चेत् न स्वीक्रियते। यतोहि संशयः शब्दात् कदाचिदपि सन्दिग्धः बोधो न भवति इत्येव। सन्दिग्धबोधो न भवति इत्येवम् अस्ति कश्चन नियमः। अतः तादृशस्थले तत्र अर्थान्तरबोध अनुपपत्तिरस्ति चेत् सः मानसबोधे विषयः इत्येवं वक्तुं शक्यते। अतः तत्र लाघवतर्कादिकमप्यपेक्षते। अतः अर्थान्तरबोध अनुपपत्तिः सा च पुनः लाघवतर्कसहकृता अस्ति चेत् लक्षणायां तात्पर्यग्राहकत्वम् अङ्गीकर्तुं शक्यते। अतः अत्र लक्षणा स्वीक्रियते। शक्तिमात्रजन्यशाब्दबोधः क्वचिदपि न प्रसिद्ध्यति चेदपि लाघवतर्कसहकृता या अर्थान्तरबोध अनुपपत्तिः सैव तत्र लक्षणा तात्पर्यग्राहिका अस्ति सर्वत्र इति कृत्वा कर्तरिप्रयोगे कर्तरि कर्मणि प्रयोगे कर्मणि च लक्षणा स्वीक्रियते। तत्र निर्णयव्यवस्था उच्यते। तत्रापि शबादिविकरणस्थले कर्तरि यगादिविकरणस्थले च कर्मणीत्येवं व्यवस्थया लक्षणा अंशः पूर्वमागतः अस्ति। शबादिविकरणस्थले कर्ता बुध्यते, यगादिविकरणस्थले इदञ्च उपलक्षणम् आदिशब्देन किङ्ग्राह्यमित्यपि पूर्वमागतम्। लक्ष्यतावच्छेदकञ्च आश्रयत्वं कर्तृत्वकर्मत्वाद्यखण्डोपाधिर्वा। लक्ष्यतावच्छेदकम् आश्रयत्वं तत्र एवं सामान्यतः भूषणसारादौ दृश्यते। आख्यातशक्यतावच्छेदकम् आश्रयत्वम् इति अनेकशक्तिकल्पनाप्रसक्तिर्नास्ति। तत्र कर्तरिप्रयोगे धातुना व्यापारः विशेषविधया भासते, अतः व्यापाराश्रयत्वं कर्तृत्वम्। कर्मणि प्रयोगे तु फलं धातुना विशेषविधया बुध्यते, धातुपदेन फलविशेषिक उपस्थितिर्जायते इत्येवम्। कर्तरिप्रयोगे तु व्यापारविशेषिक उपस्थितिर्भवति धातुना, अतः व्यापाराश्रयत्वम् आख्यातार्थः। कर्तरिप्रयोगे कर्मणि प्रयोगे धातुना फलं विशेषविधया बुध्यते, तस्मात् फलाश्रयत्वम् अर्थः। अतः अनुगमः कर्तुं शक्यते। आश्रयत्वं कर्तृत्वं कर्मत्वम् इत्याद्युच्यते चेत् अनेकशक्तिकल्पनाप्रसङ्गस्य अहं व्याकरणमतानुरोधे वदन्नस्मि। अनेकशक्तिकल्पनाप्रसङ्गः अस्ति। यतोहि कर्तृत्वं शक्यतावच्छेदकं भिन्नं, कर्मत्वं भिन्नम् इत्येवं कर्तरि एका शक्तिः कर्मणि अन्या शक्तिरिति एवं गौरवं स्यात्। ततः अनुगमः क्रियते। आश्रयत्वमेव शक्यतावच्छेदकं भवतु इत्येवम्। अनुपपत्तिः नास्ति, धात्वर्थः भिद्यते। कर्तरिप्रयोगे व्यापारः मुख्यविशेषो भवति, कर्मणि प्रयोगे फलं मुख्यविशेषं भवति इति कृत्वा तत्र उपपादनं सम्भवति इत्येवम् अभिप्रायः अस्ति। परन्तु तथा यदि उच्यते तर्हि सूत्रस्य त्यागः कृतः। सूत्रे किम् उक्तं? लः कर्मणि च भावे च अकर्मकेभ्यः कर्तरि इत्यनुवृत्तं। तर्हि कर्तरि कर्मणि भावे, तर्हि कर्ता कर्म भावः इत्येव श्रुतम्, आश्रयत्वम् इति तु न श्रुतम्। आश्रये इत्यादिकमपि तत्र न श्रुतम्। अतः कर्तृ इत्यंशस्तु त्यक्तः एव भवति। पुनः सूत्रकारेण यदुक्तं तत् वैयाकरणैरेव त्यक्तं स्यात्। गौरवमस्ति चेत् अवश्यं स्वीक्रियते एव, यतोहि तत् सूत्रेणैव उक्तमस्ति इति वक्तुं शक्यते। अतः तत्र आश्रयत्वम् इत्यादि न ग्राह्यम्। अस्मिन् मते तु लक्ष्यतावच्छेदकम् आश्रयत्वं, यत् तेषां शक्यतावच्छेदकं तदस्माकं लक्ष्यतावच्छेदकम् इत्यभिप्रायेण प्रथमतः आश्रयत्वम्। अयं पक्षः त्यज्यते
यतोहि सूत्रविरोधः स्यात्। सूत्रे च कर्तरि कर्मणि भावे इत्येवम् अस्ति इति कृत्वा उच्यते कर्तृत्वकर्मत्वाद्यखण्डोपाधिर्वा। कर्तृत्वम् अखण्डोपाधिः, कर्मत्वं च अखण्डोपाधिः। तदेव किं भवतु, लक्ष्यतावच्छेदकं भवतु इत्येवम्। अत्र आख्यातेन कर्तृत्वेन कर्ता लक्ष्यते, कर्मत्वेन च कर्म लक्ष्यते इत्येवं तच्च द्वयम् अखण्डोपाधिरूपम्। नाम किमर्थमेवमुच्यते, कर्तृत्वं नाम कृतिः इति यदि उच्यते, शक्ति एव बुद्धा अस्ति कृतिः, तर्हि पुनः लक्षण इति किमर्थम् इत्यादि स्यात्। अतः कृतिः वा कृत्याश्रयत्वं वा इत्यादि किञ्चिन्न अखण्डोपाधिरस्ति। कर्मत्वमपि अखण्डोपाधिरूपमेव। अतः तत्र इदानीं लक्षणे युज्यते, सूत्रविरोधोऽपि नास्ति। गौरवमस्ति चेदपि सह्यते सूत्रमस्ति इति कृत्वा इत्येवं लक्षणानां तात्पर्यग्राहकं भवति। लक्षणा कस्मिन् अंशे लक्षण इत्याद्यंशोऽपि अस्माभिर्दृष्टः अस्ति। व्याख्यानं न चेति न च क्वचिदपि इत्यादि यदस्ति तत्र उच्यते अयमाशयः मुख्यार्थबाधे लक्षण आश्रीयते। मुख्यार्थबोधस्य क्वचिद् उपपत्तौ अन्यत्र तद्बाधे लक्षण इति वृद्धानां व्यवहारः। कदा लक्षण आश्रीयते, मुख्यार्थः बाधितश्चेत् लक्षणा भवति। अयं मुख्यार्थः अयं लक्ष्यार्थः इति कथं ज्ञायते इति चेत्, बहुलतया यः प्रयोगो भवति सः मुख्यार्थः सामान्यतः उच्यते। मुख्यार्थः स च लक्ष्यार्थं विनापि बहुधा दृश्यते, यतः सः मुख्यार्थो भवति। अतः लक्ष्यार्थं विनैव मुख्यार्थस्य बोधः क्वचित् अपेक्षते। मुख्यार्थबोधस्य तादृशमुख्यार्थः यः अस्ति सः क्वचित् तस्य बोधः क्वचित् अनुपपन्नः इति यदि स्थितिरस्ति तर्हि तत्र लक्षणा स्वीक्रियते। अतः प्रथमतः मुख्यार्थबोधः क्वचित् उपपादनीयः। किमर्थं, लक्षणापेक्षा अयं मुख्यार्थः इति बाहुल्येन अस्य प्रयोगो वर्तते। अस्मिन् अर्थे बाहुल्येन प्रयोगः अस्ति, तस्मादयं मुख्यार्थः इत्येवं वक्तुं मुख्यार्थस्य क्वचित् उपपत्तिर् अपेक्षते। तदुत्तरकाले अन्यस्मिन् कस्मिंश्चित् स्थले तादृशः अर्थः यदि बाधितः तर्हि लक्षणा स्वीक्रियते। एवं वृद्धानां व्यवहारः अस्ति। तत्र दृष्टान्तः यथा गङ्गायां घोषः। गङ्गाशब्दः तीरं विनैव अनेकेषु स्थलेषु नदीमभिप्रेत्यैव प्रयुज्यते। सामान्यतः गङ्गायां स्नाति, एवं नदीमभिप्रेत्यैव प्रयोगः अस्ति। अतः नदी एव गङ्गाशब्दस्य शक्यार्थः अस्ति, मुख्यार्थः अस्ति। परन्तु इति मुख्यार्थबोधः क्वचित् उपपन्नः अस्ति। क्षन्तव्यः, गङ्गायां घोषः इति न, गङ्गायां स्नाति इत्यादौ मुख्यार्थः एव तत्र वर्तते, सः क्वचित् उपपन्नः अस्ति। तद् बाधः गङ्गायां घोषः इत्यत्र अस्ति इति कृत्वा तत्र लक्षणः सिद्ध्यति इति अभिप्रायः। गङ्गायां मीनाः सञ्चरन्ति इत्यादौ प्रवाहमात्रविषयकबोधः सर्वसिद्धः, शक्यार्थः एव बुध्यते, लक्ष्यार्थो नास्ति। घोषपदसमभिव्याहारे घोषाधिकरणत्वस्य प्रवाहे बाधितत्वात् तत्र तीरे लक्षणः स्वीक्रियते। घोषाधिकरणत्वं वक्तव्यं गङ्गाशब्दार्थस्य। घोषाधिकरणत्वं गङ्गामुख्यार्थस्य बाधितमस्ति, नद्याः ग्रामाधिकरणत्वं न युज्यते इत्येवम्। अतः तत्र लक्षणः स्वीक्रियते, तत्र तीरे लक्षणः स्वीक्रियते। मुख्यार्थमात्रविषयकबोधस्य क्वचिदप्यप्रसिद्धौ तु न लक्षणाश्रयणीय बीजाभावात्। क्वचिदपि मुख्यार्थविषयकबोधः एव मुख्यार्थमात्रविषयकबोधः क्वचिदपि न प्रसिद्धः। आख्यातस्थले केवला कृतिर्बुध्यते, कर्तारं कर्म वा विना केवला कृतिर्बुध्यते इति स्थितिरेव नास्ति। अतः क्वचिदपि न प्रसिद्धः अस्ति इति तत्र लक्षण आश्रयितुं न शक्यते, बीजं नास्ति इत्येवम् अभिप्रायेण। नाम अयमेव मुख्यार्थः इति कथं निश्चेतुं शक्यते इत्येवं। प्रकृते कृतिरूपमुख्यार्थमात्रविषयकबोधस्य अभावात् लक्षणाबीज अभावात् कथं ताश्रयणं, लक्षणा कथं स्वीक्रियते, कृतिरूपमुख्यार्थमात्रविषयकबोधो नास्ति इति कृत्वा कर्तारं विना कृतिमात्रबोधस्य क्वाप्यभावात् इति संशयः जायते। कथं तदाश्रयणं, किमर्थं, कर्तारं विना कृतिमात्रबोधः क्वचिदपि न दृष्टः इति कृत्वा अत्र लक्षणाश्रयणं कथम् इत्येवं संशयः जायते। संशयः मा भूत्, तादृशनियमे मानाभावात्। अत्र संशयो मा भूत् इत्यस्ति, तादृशनियमे मा भूत् नाम किमर्थं मा भूत् इति चेत् अयं नियमः नास्ति एव, अतः एवं संशयः न युज्यते इत्येवम्। नाम संशयो मा भूत् नाम
एतावत्पर्यन्तं यः अंशः प्रतिपादितः सः न युज्यते। किमर्थं? तादृशनियमे मानाभावः। शक्यार्थमात्रबोधः क्वचित् उपपन्नश्चेदेव यत्र अन्यत्र शक्यार्थस्य बाधः तत्र लक्षण इति यः वृद्धानां व्यवहारः, वृद्धानां नियमः, तादृशनियमेव किञ्चित् प्रमाणं नास्ति मानाभावादिति। न च इत्यस्य प्रमाणमस्ति इत्यत्र अन्वयः। न च प्रमाणमस्ति अतः संशयः मास्तु इत्येवम्। एतदेव उपपादयति क्वचिदपि इति। लक्ष्यार्थ अविषयकस्थले इत्येवम्। क्वचिदपि नाम लक्ष्यार्थ अविषयकस्थले शक्तिमात्रजन्यशाब्दबोधः एव तत्र न इत्येवम् वक्तुं न शक्यते। तस्यैव पदस्य प्रकृते पचति इति पदस्य अर्थान्तरलक्षणत्वं पचति इति पदस्य इत्यपेक्षया आख्यातस्य नियमोदाहरणं गङ्गायां घोषः इति। अस्य नियमस्य किम् उदाहरणं? गङ्गायां घोषः। गङ्गायां स्नाति इत्यत्र लक्ष्यार्थं विना शक्यार्थमात्रविषयकबोधो भवति। गङ्गायां घोषः इत्यस्मिन् स्थले तु शक्यार्थस्य बाधः अस्ति इति कृत्वा लक्ष्यार्थः स्वीक्रियते इत्येवमस्ति स्थितिः। इदानीम् स्वाशयः उच्यते। स्वाशयं प्रकटीयते मुख्यार्थ असम्भवस्य इवेति। इतः आरभ्य मीमांसा कक्षा। अर्थान्तरबोध अनुपपत्तेरपि लाघवतर्कसहकृतायाः इत्यस्ति। अत्र उच्यते प्रकृते धर्मिज्ञान अनापत्तेरपि धर्मिज्ञान अनापत्तिः पचति इत्यस्मात् कीदृशः पचते इति प्रश्नो भवति। इदानीमेव दृष्टमस्ति। तादृशप्रश्नान्यथानुपपत्य कर्तृविशेषजिज्ञासान्यथानुपपत्य सामान्यं पूर्वमेव ज्ञातमिति वक्तव्यम्। तत् कर्तरि लक्षणा स्वीक्रियते चेदेव लक्षणा स्वीक्रियते इति न आख्यातेन कर्ता पदार्थविधिना बुध्यते चेदेव अतः तत्र तन्नास्ति चेत् तत् तादृशसामान्यज्ञानाभावात् विशेषविषयिणी जिज्ञासा नोदेति। अतः धर्मिज्ञानं तत्र अवश्यं सम्पादनीयं। तदनुपपत्तिरेव लक्षणाबीजमिति वक्तुं शक्यते। अतिप्रसङ्गवारणाय लाघवतर्केते। इदानीं सामान्यतः वह्निमान् नव इत्यादिषु स्थलेष्वपि संशयः तत्र विरोधः प्रतीयते। तर्हि तत्रापि पुनः विरोधे लक्षणा स्वीक्रियते इत्यादि न वक्तव्यम्। अन्यत्र अतिप्रसक्तिर्मा भूत्। अतः लाघवतर्कसहकृत इत्येव। तत्रापि आश्रयलक्षणायामपि तत्रापि आश्रयलक्षणा स्वीक्रियते तर्हि तत्र व्यवस्था वक्तव्या। अतः तत्रापि इति आरब्धं। शबादीति आदिना शन्नादीनां परस्मैपदादीनां च ग्रहणं। शन् शप् शन् इत्येवं श्नुः इत्यादिकं यद्वर्तते तत्सर्वं तेन पपाचे इत्यादौ न दोषः। शब् विकरणस्य यदि लोपो भवति तादृशस्थले शप् समभिव्याहारो नास्ति तर्हि तत्र कथं कर्ता लक्ष्यते इत्येवं विचारः न कर्तव्यः। यतोहि परस्मैपदादीनामपि तत्र ग्रहणं कृतमेव अस्ति। अतः यत्र शपः तत्र लोपः अस्ति लुग्वा यदि वर्तते तर्हि तत्र कथम् इत्यादि प्रश्नः न युज्यते। द्वितीयं यगादिसमभिव्याहारे तत्र सार्वधातुके यक् इति भावसाधारणविधिविहित इत्यर्थः। सार्वधातुके यक् इति विधिविहितः यक् तादृशसमभिव्याहारे भावसाधारणविधिविहित इत्यर्थः। तेन पच्यते तण्डुलस्वयमेव इत्यादौ कर्मकर्तरि नातिव्याप्तिः। पच्यते तण्डुलस्वयमेव अत्र तावत् कर्मणः तण्डुलस्य एव यदा कर्तृत्वविवक्षा तत्काले कर्मकर्तृप्रयोगो भवति। पच्यते तण्डुलस्वयमेव इत्येवम्। अत्र तावत् पुनः कर्मान्तरस्य विवक्षा इति वक्तुं न शक्यते। एतावनयो द्वितीयान्तः प्रयोगो न भवति अस्मिन् स्थले। अतः अत्रापि यक् समभिव्याहारः वर्तते इत्येवं यक् समभिव्याहारः अस्ति कर्ता च लक्ष्यते। यक् समभिव्याहारे कर्मणः एव लक्षणम् अपेक्षते। अत्र यक् समभिव्याहारे कर्मकर्ता अस्ति किल कर्म एव कर्ता अस्ति। अतः अत्र सार्वधातुके यक् इत्यनेन विहित यक् इति अत्र ग्राह्यम्। अतः अस्य इदानीं सम्बन्धः नास्ति इत्येवम् अभिप्रायेण। आदिना चिन् आत्मनेपदादीनां ग्रहणं यगादिसमभिव्याहारे इति व्यवस्थयेति। अतः न साङ्कर्यमिति भावः। क्व कर्तरि क्व कर्मणि इत्येवं रीत्या साङ्कर्यं नास्ति। तत्र काचन व्यवस्था अस्ति। आश्रयत्वमिति आश्रयत्वं व्यापाराश्रयः कृत्याश्रयो वा कर्ता। परमतानुरोधेन व्याकरणमतानुरोधेन व्यापाराश्रयः कर्ता। अस्मन्मतानुरोधेन कृत्याश्रयो वा कर्ता। फलाश्रयः कर्म।
तत्र फलव्यापारयोः धात्वादिलभ्यत्वात् अनन्यलभ्यः आश्रयः एव आख्यातलक्ष्यः। अतः आश्रयत्वम् आख्यातलक्ष्यतावच्छेदकमिति भावः। फलं वा व्यापारो वा धातुना बुध्यते परमतानुरोधेन। अस्मन् मते फलं धातुना नैव बुध्यते इति उच्यते। अस्तु, फलं वा व्यापारो वा धातुना बुध्यते। अतः तत्र फलाश्रयः व्यापाराश्रयः इत्यत्र फलस्य फलमन्तर्भाव्यलक्षण इति नास्ति। अनन्यलभ्य शब्दार्थ इत्येवमस्ति इति कृत्वा आश्रयः एव लक्ष्यः। अतः आश्रयत्वं लक्ष्यतावच्छेदकम् इत्येवम्। वस्तुतः स्वसिद्धान्ते इदं नेष्यते। अतः कर्तृत्वकर्मत्वात् यखण्डोपाधिर्वै इत्येवम् उक्तम्। आदिपदं सम्पाताजातं तद्ग्राह्यस्य अभावात्। अत्र वस्तुतः कर्मणि भावे च अकर्मकेभ्यः तत्र भावत्वम् इत्यपि वक्तुं शक्यते। यतोहि भावे प्रयोगे स्थीयते इत्यादिषु स्थलेषु सुप्यते स्थीयते इत्येवम् इत्यस्मिन् स्थले आख्यातेन भावः लक्षणीयः अस्ति। अस्माभिः सूत्रं प्रमाणमिति स्वीकृतम्। तस्मात् तत् सूत्रानुरोधेन भावे अपि लक्षण स्वीकार्या अस्ति। यतः आदिशब्देन भावत्वं स्वीकर्तुं शक्यते। इदानीं तावत् कर्तृत्वं कर्मत्वं द्वयमेव इति व्याख्याकाराः वदन्ति। अस्तु, इदानीं कर्तृत्वादेः अखण्डोपाधित्वप्रसाधनं। कर्तृत्वम् अखण्डोपाधिः। इदानीं सम्प्रत्येव उक्तं कर्तृत्वकर्मत्वात् यखण्डोपाधिर्व इति। कर्तृत्वम् अखण्डोपाधिरिति किमर्थं स्वीक्रियते इत्येवम्। अखण्डोपाधित्वप्रसाधनम्। कर्तृत्वादिकं हि कृत्याश्रयत्वादिसमनीयतः अखण्डः धर्मः अनुगतव्यवहारसाक्षिकः। कर्तृत्वं नाम किम् इति चेत् कृत्याश्रयत्वादिसमनीयतः अखण्डः धर्मः। आदिशब्देन कर्मत्वं स्वीकर्तुं शक्यते, परन्तु अत्र कृत्याश्रयत्वम् इति त्यक्त्वा अन्यत् किञ्चित् वक्तव्यं भवति। कर्तृत्वस्थले तु इदमस्ति। कृत्याश्रयत्वादिसमनीयतः खण्डः धर्मः एव कर्तृत्वम् इति स्वीक्रियते। अनुगतव्यवहारसाक्षिकः अयं कर्ता इत्यादि व्यवहारानुरोधेन अयं कर्तृत्व आश्रयसमनीयता खण्डधर्मः एव कर्तृत्वमिति, न तु कृत्याश्रयत्वादिकमेव। अनुगतव्यवहारसाक्षिकः इत्यादि उच्यते, तर्हि कृत्याश्रयत्वमादाय एव वक्तुं शक्यते। पुनः अखण्डः धर्मः इति किमर्थं स्वीक्रियते प्रश्नः स्यात्। तदर्थमुच्यते कृत्याश्रयत्वादिकमेव इति न तथात्वे। यदि कृत्याश्रयत्वमेव कर्तृत्वं स्यात् तथात्वे चैत्रेण पाकः क्रियते इत्यत्र चैत्रेण पाकः इत्येतावतैव चैत्रनिष्ठकृतिसाध्यः पाकः इत्यर्थबोधोपपत्तेः पुनः क्रियते इति कृतिवाचकपदप्रयोगवैयर्थ्यापत्तेः। अत्र चैत्रेण पाकः क्रियते इति प्रयोगः प्रामाणिकः एव अस्ति, परन्तु अत्र क्रियते इति पुनः प्रयोगः अस्ति। चैत्रेण इति तृतीया वर्तते, कर्मणि प्रयोगः अस्ति इति कृत्वा तृतीयायाः कर्तृत्वमर्थः कर्तृकरणयोः अनभिहितयोः कर्तृकरणयोः तृतीय इत्यनेन अत्र कर्तरि तृतीया अस्ति चैत्रेण इत्यस्मिन् स्थले। तर्हि कर्तृत्वं तत्र बुध्यते इति वक्तव्यं। कर्तृत्वं नाम कृत्याश्रयत्वं, नाम तृतीयया कृतिः बुद्धा अन्ततो गत्वा। कर्तृत्वं बुद्धं तेन च कृतिरपि बुद्धा अस्ति इति। अतः चैत्रेण इत्यत्र चैत्रसमवेता कृतिः इत्येवं बोधो जातः। पुनः तर्हि चैत्रेण पाकः इत्येतावन्मात्रमेव अलमासीत्, क्रियते इति पुनः कृतेर्बोधः किमर्थम् अपेक्षैव नास्ति। चैत्रेण पाकः इत्येतावतैव चैत्रनिष्ठकृतिसाध्यः पाकः इत्यर्थबोधः उपपादयितुं शक्यते। पुनः क्रियते इति किमर्थम् इति प्रश्नः अस्ति। अतः तत्र अतः तृतीया बुध्यमान कृतिः यदि पूर्वमेव कृतिर्बुद्धा अस्ति तर्हि पुनः क्रियते इति पदप्रयोगः व्यर्थः। तस्मात् कृत्याश्रयत्वं कर्तृत्वम् इति न वक्तव्यम् इत्यर्थबोधोपपत्तेः। पुनः क्रियते इति कृतिवाचकपदप्रयोगवैयर्थ्यापत्तेः। तत्र घटः नीलः घटः इति यदि उच्यते तत्र आख्यातं विनैव आख्यातान्तपदं विनैव शाब्दबोधः नैयायिकैरुपपाद्यते नीलाभिन्नः घटः इत्येवं। तर्हि यो यः अंशः तत्र अस्ति, नीलः घटः अस्ति इत्याद्यपेक्षा नास्ति किल, नीलः घटः तावन्मात्रेण आलं। तद्वत् चैत्रेण पाकः क्रियते इति
इति युज्यते। परन्तु चैत्रेण पाकः इत्येतावन्मात्रमपि अलं स्यात्। परन्तु तथा प्रयोगो नास्ति इति कृत्वा अ, अ, नाम तत्र क्रियते इति तृतीयया कृतिर्न बुद्धा इति वक्तव्यं। न बुद्धा इति कृत्वैव क्रियते इति पुनः तत् पदमपेक्षितं भवति इत्येवम् अभिप्रायः। अतः तृतीयया कर्तृत्वं तु बुद्धं, कृतिर्न बुद्धा इति वक्तव्यम्। अतः कर्तृत्वमन्यते, कृतिरन्या इत्येवम् उपपादयितुं शक्यते। तर्हि कर्तृत्वं नाम किम् इति प्रश्नः आयाति। तद् इत्थम् इति निर्वक्तुं न शक्यते। अतः अखण्डोपाधिरेव। अतः कर्तृत्वादिकम् अखण्डमेव तृतीयाद् व्यर्थः। तस्य च आश्रयत्वादिवदेव कृत्यादिनिरूपितत्वादिधर्मकल्पनात् चैत्रनिष्ठ कर्तृत्वनिरूपक कृतिसाध्यः पाकः इत्यर्थबोधोपपत्तिः। तस्य च आश्रयत्वादिवदेव आश्रयत्वं यथा निरूप्यनिरूपकभाव आपन्नमस्ति, भावसम्बन्धी अस्ति, तद्वत् अस्य कर्तृत्वस्यापि तथा अस्माभिः स्वीक्रियते। सामान्यतः अखण्डोपाधिधर्मस्य किं नाङ्गीक्रियते, ससम्बन्धिकत्वं नाङ्गीक्रियते। अखण्डोपाधिधर्मः ससम्बन्धिकः सामान्यतो न भवति। प्रकृते इदानीं निरूप्यनिरूपकभावः यद्युच्यते तर्हि ससम्बन्धिकत्वं सप्रतीकत्वम् आयाति, परन्तु अङ्गीक्रियते। आश्रयत्व यथा अस्ति, कृत्याश्रयत्व आश्रयत्वस्य यथा निरूपकसापेक्षा अस्ति, तद्वदत्रापि स्वीक्रियते इत्येवम्। आश्रयत्वादिवदेव कृत्यादिनिरूपितत्वादिधर्मकल्पनात् चैत्रनिष्ठकर्तृत्वनिरूपक कृतिसाध्यः पाकः। कृत्यादिनिरूपितत्वादिधर्मो नाम धात्वर्थ आख्यातार्थः वा। तादृश आख्यातार्थ आख्यातार्थ नाम इदानीं धात्वर्थ इति भवति, यतोहि इदं च परमतेनोक्तमित्युच्यते अग्रे गत्वा। अतः धात्वर्थादिनिरूपितत्वं कर्तृत्वस्य अङ्गीक्रियते। यतोहि इदं कर्तृत्वं वस्तुतः सम्बन्धरूपमस्ति इति कृत्वा तस्य अवश्यं धात्वर्थे अन्वयः वक्तव्यः परमते। परमते नाम सामान्यतः धात्वर्थे अन्वयः वक्तव्यः इति कृत्वा निरूपितत्वरूपधर्मकल्पनमपि दोषाय न भवति। यथा आश्रयत्वादिषु अस्ति तद्वदत्रापि स्वीकर्तुं शक्यते। खण्डोपाधिश्चेदपि सप्रतीकत्वकल्पनं दोषाय नास्ति इत्यभिप्रायः। अतः चैत्रनिष्ठ कर्तृत्वं चैत्रेण इत्यनेन चैत्रनिष्ठं कर्तृत्वं तन्निरूपकः क्व अन्वेति इति चेत् क्रियते इत्यत्र अन्वेति, तन्निरूपक कृतिसाध्यः पाकः इत्येवम्। अत्र आख्यातस्य साध्यत्वमित्यर्थः। अतः धात्वर्थस्य कृतिः इत्यर्थः, कृतिसाध्यः पाकः, पाकमुख्यविशेषकबोधो भवति इत्यर्थः बोधोपपत्तिः। इदं च परमतेनोक्तं, यतोहि पाकमुख्यप्रथमान्तमुख्यविशेषकः बोधः अत्र इदानीम् उपपादितः। अतः नैयायिकमताभिप्रायेण एवं निरूपणं कृतमस्ति। स्वमते उक्तकृतिसाध्यत्वं पाकवृत्ति इत्येवं शाब्दबोधस्य वक्ष्यमाणत्वात् स्वमते अन्यादर्शमेव तत्र वर्तते। यतोहि तत्र आख्यातार्थ कृतिमुख्यविशेषकः बोधः एव इष्यते इति कृत्वा कृतिमुख्यविशेष इत्यपेक्षया आख्यातार्थः यः कश्चन यः कश्चन इति न, तत्र कृतिः वा कृतिस्थाने यदा याति भावना इत्युच्यते अनुगमः, तन्मुख्यविशेषकबोधः अस्माभिः स्वीक्रियते इति कृत्वा उक्तकृतिसाध्यत्वं नाम चैत्रनिष्ठ कर्तृत्व निरूपककृतिसाध्यत्वम् इत्येवं। कृतिः धात्वर्थः तत्साध्यत्वम् इत्येवम्। आख्यातार्थः पाकवृत्ति आख्यातार्थस्यैव मुख्यविशेषत्वम् अपेक्षते। अतः पाकः निष्ठत्वसम्बन्धेन साध्यत्वेन इति। अतः चैत्रनिष्ठकर्तृत्वनिरूपक कृतिसाध्यत्वं पाकवृत्ति इत्येवं बोधो भवति इत्येवम् अग्रे निरूप्यते। कथम् अन्वयः केषामर्थानां कस्मिन् कथम् अन्वयः इत्यादिकं सर्वमग्रे निरूप्यते। सर्वथा कर्तृत्वादिकम् अखण्डोपाधिरेव, कृत्याश्रयत्वमिति न वक्तव्यम्। इष्टञ्च एतत् प्राचाम् अपि एवमेव इष्यते। किमर्थं? दम्पत्योर्व्यासज्यवृत्तिकर्तृत्वसिद्ध्यर्थम्। तत्र प्राचीनानां नाम सामान्यतः मीमांसकानां सर्वेषामपि दम्पत्योः व्यासज्यवृत्तिकर्तृत्वम् इष्यते। दम्पत्योः व्यासज्यवृत्तिकर्तृत्वं नाम
यजमानस्य यत् कर्तृत्वं तदपेक्षया पत्न्याः कर्तृत्वमन्यत् इति नास्ति। नाम तथा सति भिन्नं कर्तृत्वम् आयाति चेत् अधिकारभेदः स्यात्। अतः व्यासज्यवृत्ति एकमेव कर्तृत्वम् इति इष्यते मीमांसकानाम्। अतः यद् उक्तं तत् प्राचीनानामपि इष्यते। यतोहि मीमांसकानाम् अयं सिद्धान्तः दम्पत्योर्व्यासज्यवृत्तिकर्तृत्वम् अस्ति इति। अतः अखण्डोपाधित्वम् अनादाय एतद् प्रतिपादयितुं न शक्यते। कृत्याश्रयत्वम् इत्यादि प्रतिपादयितुं न शक्यते। कृत्याश्रयत्वम् इति यदि स्वीक्रियते आश्रयभेदेन आश्रयत्वं भिद्यते इति कृत्वा किं स्यात्? एकं कर्तृत्वं पतिपत्न्योः इति वक्तुं न शक्यते। दम्पत्योः एकं कर्तृत्वम् इति वक्तुं न शक्यते। व्यासज्यवृत्तिकर्तृत्वं नाम किम्? एकः एव धर्मः उभयत्र पर्याप्तः इत्येवम् अभिप्रायः। तत्तु न सेद्ध्यति। अतः कृत्याश्रयत्वम् इत्यादि न ग्राह्यम् इति एकं। अपरमपि तत्र दृष्टान्तं प्रदर्शयति ग्रन्थकारः। अग्निशोमयोः व्यासज्यवृत्तिदेवतात्वसिद्ध्यर्थञ्च प्रकृते कर्तृत्वसम्बन्धः नास्ति। व्यासज्यवृत्तिधर्मः अन्यत्र अङ्गीकृतः। तद् अखण्डोपाधि नाम सामान्यतः आश्रयत्वादिघटितं चेत् तद् उपपादयितुं न शक्यते। अतः एतादृश अखण्डोपाधिः इत्यादि स्वीकृत्य अस्माभिर्निरूपणं क्रियते इत्येवम्। अग्निशोमयोः व्यासज्यवृत्तिदेवतात्वम् इष्यते। अग्निशोम अग्निशोमीययागवाक्ये अग्निशोमीयं हविः इत्येवं किञ्चित् तत्र स्वीक्रियते चेत् यो दीक्षितः यदग्निशोमीयं पशुमालभते इत्यादिषु अग्निशोमीयम् इत्यस्ति। तत्र देवता तद्धितः अस्ति। देवता तद्धितेन देवतात्वम् अवगम्यते। तद्धितेन देवतात्वम् अवगम्यते। तच्च देवतात्वम् अग्निशोमयोः व्यासज्यवृत्ति इत्यपि स्वीक्रियते। अग्निशोमयोः व्यासज्यवृत्तिदेवतात्वं स्वीक्रियते। अग्नौ देवतात्वमन्यत् सोमे देवतात्वमन्यत् इति न, मिलित्वा एकं देवतात्वमिति। अतः तदपि आश्रयत्वादिघटितं देवतात्वम् इत्यादि यत्किञ्चिदेवं निरूप्यते चेत् अनुपपत्तिरस्ति। अतः तत्र अखण्डोपाधिः इत्येव स्वीकार्य। अन्यथा कृत्याश्रयत्वरूपकर्तृत्वस्य यज्यमानद्रव्योद्देश्यत्वरूपस्य च देवतात्वस्य आश्रयभेदेन भिन्नतया व्यासज्यवृत्तित्वसिद्धान्त अनुपपत्तेः। कृत्याश्रयत्वं कर्तृत्वमिति यदि उच्यते आश्रयत्वम् आश्रयभेदेन भिद्यते। अतः दम्पत्योः एकं कर्तृत्वमिति न भवति। किञ्च त्यज्यमानद्रव्योद्देश्यत्वम् इत्यदि उच्यते। द्रव्योद्देश्यत्वं नाम त्यज्यमानद्रव्य तादृशद्रव्यत्यागसमकालिक उच्चारण विषयत्वम् इत्येवं भवति। उच्चारणविषयत्वं नाम उच्चार्यमाणत्वम्। उच्चार्यमाणत्वं तद्भेदेन शब्दभेदेन उच्चार्यमाणत्वमपि भिद्यते। अतः अग्निशोमयोः एकं देवतात्वमिति न स्यात्। अतः तत्र आश्रयभेदेन भिन्नतया व्यासज्यवृत्तित्वसिद्धान्तः नोपपद्यते। अतः कर्तृत्वं कर्मत्वं च लक्ष्यते। अखण्डोपाधिरिति अवश्यं स्वीकार्यम् इति तादृशं कर्तृत्वम् अखण्डोपाधिरूपं यदस्ति तल्लक्ष्यतावच्छेदिकीकृत्य कर्तृकर्मणोः आख्यातस्य लक्षणा कर्तरि कर्मणि च आख्यातस्य लक्षणा स्वीक्रियते इत्येवं तत्र अखण्डोपाधित्वं प्रदर्शितम्। एवञ्च तादृशकर्तृत्वमाश्रित्य लक्षणा स्वीक्रियते इत्यंशः उपपादितः। देवोपपादयति कर्तृत्वादिकमिति। कर्तृत्वादिकं हि इति तदेव उपपादितम् अखण्डोपादित्वम्। अदिना कर्मत्वस्य ग्रहणं कृत्याश्रयत्वेति कृत्याश्रयत्वादिसमनीयता। कृतिवाचकात् क्रीधातोः कर्तरि तृच् प्रत्यये कर्तृशब्दः निष्पद्यते। कर्तृत्वं नाम किम् इति चेत् कर्तृत्वम् इति शब्दः कथं निष्पद्यते? कृतिवाचकात् क्रीधातोः कृतिरर्थः। तस्मात् धातोः कर्तरि तृच् प्रत्ययः क्रियते चेत् कर्त इति शब्दः निष्पद्यते। तत्र कृतेः धातुनैव लाभात् आश्रयमात्रं कृदर्थः इति भावः। कृत्याश्रयत्वादि अतः आश्रयत्वमात्रं भवतु, अन्यथा तत्र पुनः द्विरुक्तिः स्यादित्येवम्। आश्रयमात्रं कृदर्थः अतः कृत्याश्रयत्वम् इत्येवं लब्धम्। पुनः तत्रापि कर्ता इत्यादि स्वीक्रियते। पुनः
द्विवारम् इत्यादिकं तत्र स्यात् अतस्तद्वारणार्थम् एवम् उच्यते कृत्याश्रयत्वम् कर्तृत्वं कृत्याश्रयत्वम् क्री धातोः कृतिरर्थः तृच् प्रत्ययस्य आश्रयः इत्यर्थः त्वम् इति सुल्यम् अतः कर्तृत्वं नाम कृत्याश्रयत्वम् इति उपपादयितुं शक्यते इति इति चेत् तत्र तथा नास्ति कृत्याश्रयत्वादि समन्यतः अन्यः कश्चन धर्मः अस्ति इत्येव अनुगत इति कर्ता कर्ता कर्म कर्म इत्याद्यनुगतव्यवहारसाक्षिकः इत्यर्थः अयमपि कर्ता सोऽपि कर्ता इदमपि कर्म तदपि कर्म इत्येवम् अनुगतव्यवहारः अस्ति तादृश अनुगतव्यवहारसाक्षिकः वर्तते इत्येवं खण्डोपाधिधर्मः अनुगतव्यवहारसाक्षिकः वर्तते तथात्वे नाम कृत्याश्रयत्वादिरूपत्वे कृत्याश्रयत्वमेव यदि कर्तृत्वम् इत्यादि स्यात् चेत् एवम् इत्येतावतैव चैत्रेण पाकः इत्येतावतैव अर्थबोधोपपत्तेः इत्यस्ति क्रियते इति पद अनपेक्षेण एतावन्मात्रप्रयोगेणैव चैत्रेण पाकः क्रियते इति पदमनुच्चार्य चैत्रेण पाकः इत्येतावन्मात्रम् इत्युच्चार्यते चेदेव तत्र बोधः उपपादितः स्यात् तथा तु नास्ति कर्तृत्वस्य तृतीयार्थत्वादाह चैत्रनिष्ठकृति इति चैत्रनिष्ठकृतिसाध्यः पाकः इत्येवम् उक्तम् तत्र कर्तृत्वं तृतीयार्थः कर्तृत्वं च कृत्याश्रयत्वं कृत्याश्रयत्वं नाम कृतिरेव तस्मात् चैत्रनिष्ठकृतिः इत्येवम् अंशः तत्र तृतीयायाः कर्तृत्वम् अर्थः इत्यभिप्रेत्य एवम् उक्तम् पुनः अर्थ उपबोधोपपत्तेः पुनः क्रियते इति कृतिवाचकपदप्रयोगः वियर्थ्यापत्तेः अतिरिक्ततया पुनः नाम अतिरिक्ततया इत्यर्थः वैयर्थ्यापत्तेः इति तृतीयायाः क्रियते इति पदस्य च तुल्यार्थकतया चैत्रेण पाकः इत्येतावतैव कृतिबोधसम्भवात् क्रियते इति पदप्रयोगः अनर्थकः स्यात् तृतीयायाः अपि कर्तृत्वमर्थः क्रियते नाम कृतिरर्थः क्रियते इत्यनेनापि कृतिर्बुध्यते अतः तुल्यार्थकानां पुनः अप्रयोगः इत्येवं रीत्या पुनः चैत्रेण पाकः इत्येतावन्मात्रेण कृतिबोधः जातः अस्ति इति कृत्वा क्रियते पदप्रयोगः अनर्थकः अखण्डस्य कर्तृत्वस्य तृतीयाबोध्यत्वे तु कृतिसाध्यत्वबोधनाय क्रियते इति पदप्रयोगः सार्थकः इति भवति इति तु कर्तृत्वं न कृत्याश्रयत्वम् अपि तु तत् समन्यतः कश्चन अखण्डः धर्मः इत्यदि स्वीक्रियते तर्हि तृतीयया विभक्त्या कृतिसाध्यत्वबोधो न जातः कृतेर्बोधो कृतिसाध्यत्वमिति न कृतेर्बोधो न जातः इति कृत्वा कृतिसाध्यत्वादिबोधार्थं क्रियते इति पदप्रयोगः आवश्यकः एव इत्येवम् तृतीयाद्यर्थः इति आदिना कात्यायनमते प्रथमायाः कृद्योगनिमित्तकषष्ठ्याश्च ग्रहणं प्रथमायाः कृद्योगनिमित्तकषष्ठ्याश्च ग्रहणं कर्तृत्वादिकं तु तृतीयाद्यर्थः कर्तृत्वादिकम् अखण्डमेव तृतीयाद्यर्थः इत्येवमस्ति तत्र एतेषां मते कात्यायनमते अभीतकारके प्रथम इत्यस्ति यत्र आख्यातेन कर्तृत्वम् अभिहितं तत्र प्रथमयाः अपि कर्तृत्वमर्थः अतः कात्यायनमते प्रथमाया अपि ग्रहणं कर्तुं शक्यते कृद्योगनिमित्तकषष्ठ्याश्च ग्रहणं कृष्णस्य कृतिः इत्येवमुच्यते कृष्णस्य पाकः इत्येवं किञ्चित् तत्र यदि निरूपणं क्रियते कृद्योगनिमित्तकषष्ठी अस्ति तत्रापि षष्ठ्याः कर्तृत्वम् अर्थः अस्ति इत्येवं षष्ठ्याश्च ग्रहणम् इदमेव च प्रकृते कर्त्राख्यातलक्ष्यतावच्छेदकम् अयं यः अखण्डोपाधिधर्मः अस्ति स एव कर्त्राख्यातलक्ष्यतावच्छेदकः कः अस्ति कृत्प्रत्ययशक्यतावच्छेदकं चेति बोध्यं कृत् प्रत्ययः कृच् इत्यादि ये कृत् प्रत्ययाः वर्तन्ते तत् शक्यतावच्छेदकमपि अयमेव अखण्डोपाधिधर्मः एव वक्ष्यते चेदमुपरिष्टात् नन्वेवं तस्य निर्धर्मकत्वात् तत्र निरूपकत्वादिव्यवहारः भज्येत इत्यतः तस्य च अखण्डोपाधिनां सप्रतियोगिकत्वं नाङ्गीक्रियते अतः निर्धर्मकः अस्ति सः इति कृत्वा निरूपकत्वादिव्यवहारः कथम् एतन्निरूपकः एतन्निरूपितः इत्यादिव्यवहारः कथम् एवंशः भज्यते किल इति चेत्
तत् स्वीक्रियते। अखण्डस्यापि कर्तृत्वादेरित्यर्थः। तस्य च इत्यस्य अखण्डस्यापि कर्तृत्वस्य तस्य च आश्रयत्वादिवदेव इति। अखण्डरूपस्यापि तस्य एवं स्वीक्रियते। बोधोपपत्तेरिति एवमेव अखण्डसम्प्रदानत्वादिस्थलेऽपि बोध्यं सर्वत्र इत्थमेव कर्तृत्वं कर्मत्वं सम्प्रदानत्वम् इत्येवम् अखण्डोपाधिरूपं स्वीक्रियते। अनन्तरं तत्र कश्चन शाब्दबोधः उक्तः इदं च परमतेनोक्तम् इति। परमतं किम् इति चेत् नैयायिकमतेन इदं इदं नाम बोधस्वरूपम् अस्मन्मते तु उच्यते स्वमतम् उपसंहरति सर्वथा कर्तृत्वादिकम् अखण्डोपाधिरिति अखण्डोपाधिरिति निगमनं कृतम्। कर्तृत्वादिकम् अखण्डोपाधिरूपम् इति प्राचीनैः अपि अवश्यमङ्गीकार्यम् इत्याह इष्टं चेति। इच्छाविषयः इत्यर्थः। प्राचीनैरप्येवमेव तत्र ग्राह्यम्। एतत् इष्टं चेतत् एतत् नाम कर्तृत्वादिकम् अखण्डोपाधिरूपम् इत्येतत् अयमंशः। प्राचां पार्थसारथिप्रभृतीनामपि एवमेव इष्यते। कर्तृत्वसिद्ध्यर्थम् अखण्डोपाधि न व्यासज्यवृत्तिकर्तृत्वसिद्ध्यर्थम् इत्येवं दम्पत्योः तयोः कर्तृत्वं व्यासज्यवृत्ति इति सर्ववाक्यविदां सम्मतं तत्सिद्ध्यर्थम् इत्यर्थः। तयोः दम्पत्योः व्यासज्यवृत्तिकर्तृत्वमिति सर्ववाक्यविदां वाक्यविदा नाम मीमांसकानां सम्मतमस्ति। अतः तत्साधनार्थं कर्तृत्वम् अखण्डोपाधिरूपधर्मः इति अवश्यम् अङ्गीकार्यम्। देवतात्वसिद्ध्यर्थमिति तयोर्देवतात्वं व्यासज्यवृत्ति इति सर्वैर्मीमांसकैरङ्गीकृतम्। अत्र तयोर्नाम अग्निशोमयोः देवतात्वं व्यासज्यवृत्ति इति मीमांसासिद्धान्तः। तत्सिद्ध्यर्थमपि देवतात्वम् अखण्डोपाधिः इत्यवश्यम् अङ्गीकार्यम्। अन्यथा श्रमः भवति। अन्यथा कर्तृत्वादेः अखण्डत्व अनङ्गीकारे आश्रयभेदेन कर्तृत्वस्य आश्रयः पतिः पत्नी च तथा देवतात्वस्य आश्रयः अग्निः सोमश्च तद्भेदेन आश्रयभेदेन आश्रयत्वं भिद्यते। आश्रयत्वं भिद्यते चेत् कृत्याश्रयत्वरूपं कर्तृत्वमपि भिद्यते इति कृत्वा एकं कर्तृत्वं न स्यात् इत्येव। भिन्नतया इति कर्तृत्वस्य पतिनिष्ठस्य पत्नीनिष्ठस्य च भिन्नभिन्नत्वेन व्यासज्यवृत्तित्वं नोपपद्येत। तर्हि कथं व्यासज्यवृत्तित्वम् अपेक्षते? अनेकनिष्ठस्य एकस्य द्वित्वादेः व्यासज्यवृत्तित्वदर्शनात्। व्यासज्यवृत्तिपदार्थश्चेत् एकः एव अनेकनिष्ठः अपेक्षते तथा तु अत्र वक्तुं न शक्यते कर्तृत्वमिति स्वीक्रियते चेत्। कर्तृलक्षणवादमुपसंहरति अतः इति। अतः कर्तृत्वं कर्मत्वं च लक्षितावच्छेदिकीकृत्य कर्तृकर्मणोः आख्यातस्य लक्षण इत्यस्ति। अतः कर्तृत्वकर्मत्वाभ्यां कर्तृकर्मबोधार्थम् आख्यातस्य तत्र लक्षणा स्वीकार्य अतस्तत्र संख्यान्वयो युज्यते एव इति भावः। कर्तृत्व आश्रयानुरोधेन तत्र धर्मिबोधानुरोधेन सूत्राद्यनुरोधेन च तत्र अवश्यं लक्षण स्वीक्रियते एव। तथा संख्यायास्तत्रैव अन्वयः युज्यते। प्रथमान्तार्थे अन्वयः इत्याद्यपेक्षा नास्ति। तदुत्तरकाले एतावत्पर्यन्तं यः अंशः निरूपितः अस्ति तत् सामान्यतः निरूपणम् अस्ति। वस्तुतः कर्तृत्वं लक्ष्यतावच्छेदकम् इत्युक्त्वा कर्ता लक्ष्यः इत्यंशः निरूपितः, परन्तु एवं सर्वत्र न भवति। अतः अग्रे विचारः आरब्धः। यजेत इत्यादौ दम्पत्योः सहाधिकारात् कर्तृत्वे लक्षणा स्वीक्रियते इति पक्षः। कर्तृत्वे लक्षणा इति इदञ्च औत्सर्गिकीं रीतिमनुसृत्य उक्तम्। एतावत्पर्यन्तं यदुक्तं कर्तृत्वं लक्ष्यतावच्छेदकीकृत्य कर्ता लक्ष्यते इति यः अंशः अयमंशः इदं यद् निरूपणमस्ति तद् औत्सर्गिकीं रीतिमनुसृत्य निरूपणं कृतमस्ति, उपपादनं कृतमस्ति। सार्वत्रिकं न इत्यंशः इति अनेन वाक्येन द्योत्यते। यद् एतावत्पूर्वं निरूपितं न तन्न सार्वत्रिकं क्वचिदेव। तर्हि स्थलविशेषे कथं भवति इति एतद्वक्तुं यत्र इत्येवं। यत्र षष्ठोक्तन्यायेन आश्रय अनेकत्वग्राहकं प्रमाणान्तरमस्ति यथा दम्पत्योः, तत्र विधिवाक्ये एकवचनश्रवणात् आख्याते न आश्रयलक्षणा एकत्व अनन्वयापत्तेः।
षष्ठोक्तन्यायेन आश्रयानेकत्वग्राहकं प्रमाणान्तरमस्ति। तत्र यजेत स्वर्गकामः इति वाक्यं स्वीकृत्य विचारः यदा क्रियते तत्र षष्ठोक्तन्यायेन पतिपत्न्योः सहाधिकारः इत्येवं तत्र उक्तः अस्ति। आश्रयानेकत्वं यद्यपि यजेत स्वर्गकामः इत्यत्र आख्यातेन एकत्वं बुद्धं परन्तु तत्र अन्यत्र पत्नी नास्ति चेत् पत्युः तत्र पत्न्यभावे पत्नीकर्तृकपदार्थलोपः स्यात् पतिकर्तृकप्रयोगे। पत्नीकर्तृकप्रयोगे च पतिकर्तृकपदार्थस्य लोपः स्यात्। अतः अनयोः मिलिततया अधिकारः अस्ति इत्येवं सः अधिकारः। तर्हि मिलिततया अधिकारश्चेत् एकत्वं कथं? तत्र यथा अग्निन् आदधीयातां क्षौमे वसानु आदधीयाताम् इत्येवं तथा यथा प्रयोगो भवति तद्वद् यजेयाताम् इति किञ्चित् वक्तव्यं यजेत इति एकवचनं कथं घटते इत्येवं इत्येवं आश्रयानेकत्वग्राहकं प्रमाणान्तरमस्ति। इत्येवं रूपेण तत्र पत्नीकर्तृकप्रयोगः अन्यः पतिकर्तृकप्रयोगः अन्यः इत्यादि वक्तुं न शक्यते। अतः एकस्मिन्नेव प्रयोगे उभयोः कर्तृत्वम् इति वक्तव्यं। तथा सति आश्रयानेकत्वम् आगतं यथा दम्पते स्थले तत्र विधिवाक्ये एकवचनश्रवणात् यजेत स्वर्गकामः इति विधिवाक्ये एकत्वं श्रूयते। एकवचनश्रवणमस्ति तेन एकत्वं रूप अर्थः अवगम्यते। इदानीम् एकत्वम् इति उच्यते पुनः एकः कर्ता इति तु वक्तुं न शक्यते। एकत्वं च सामानाधिकरणसम्बन्धेन कृतो अन्वेति इति वक्तव्यं सामान्यतः। तर्हि एकत्वाश्रय कर्तृककृतिः इत्येवं किञ्चित् भविष्यति। एककर्तृका कृतिः इत्येवं किञ्चित् भविष्यति। तथा तु वक्तुं न शक्यते। एकः अत्र कर्ता कर्तृद्वयमस्ति एकत्वं तत्र वक्तुं न शक्यते किल इत्येवं। प्रत्येकमेकत्वमस्ति तथापि प्रत्येकमेकत्वमादाय तत्र विचारः न भवति। अतः तदभिप्रायेण एकवचनं न ग्राह्यं। तथा सति बहवः बालकाः गच्छन्ति चेदपि बालः गच्छति इति पदप्रयोगः स्यात्। प्रत्येकमेकत्वमादाय व्यवहारः उपपद्यते इत्येवं। तथा तु नास्ति किल बालाः गच्छन्ति इत्येव तद्वदत्रापि एकवचनं न घटते इत्येवम्। अतः तत्र आश्रयलक्षणा न आश्रयो नाम कर्ता लक्ष्यते इति न कर्तृत्वं लक्ष्यतावच्छेदकं कर्ता लक्ष्यः इति तु न भवति। एकत्वानन्वयापत्तेः एकत्वस्य अन्वयो न स्यात् इत्येवम्। अतः तत्र किं स्वीक्रियते अतः तत्र द्वित्वलक्षणायां प्रमाणाभावात् आख्यातेनैव लाघवात् कर्तृत्वत्वेन कर्तृत्वं लक्ष्यते न तदाश्रयोऽपि तस्य अर्थादेव बोधो भवत्येः। तर्हि इदानीं तत्र इदानीम् एकवचनं नोपपद्यते इति स्थितिः। आश्रयद्वयमस्ति एकवचनं नोपपद्यते तर्हि तत्र द्वित्वमेव लक्ष्यताम् इत्यपि उपपद्यते। द्वेधा उपपादयितुं शक्यते। कथम्? एकवचनस्य द्वित्वे लक्षण अथवा कर्तृत्वं कर्ता न लक्षणीयः अपि तु कर्तृत्वं लक्षणीयम् इति वा उपपादयितुं शक्यते। किं विनिगमकम् इत्येतदत्र उक्तं द्वित्वलक्षणायां प्रमाणाभावात्। द्वित्वलक्षणायां किञ्चित् प्रमाणं नास्ति। कः अर्थः इति चेत् द्वित्वं लक्ष्यते चेत् सार्वत्रिकं न भवति। किमर्थम्? इदानीं दर्शपूर्णमासाभ्यां स्वर्गकामो यजेत इति एकं विधिवाक्यमस्ति। इदं च विधिवाक्यं सर्वेषां समानं। सर्वेषां पुरुषाणाम् इदं विधिवाक्यं समानमस्ति। कश्चित् पुरुषः एकपत्नीकः अस्ति कश्चित् पुरुषः द्विपत्नीकः अस्ति कश्चित् पुरुषः बहुपत्नीकः अस्ति। तर्हि तत्र यः द्विपत्नीकः अस्ति तत्र आश्रयद्वयं यत्र त्रिपत्नीकः अस्ति एकपत्नीकः न यत्र एकपत्नीकः अस्ति तत्र आश्रयद्वयं यत्र द्विपत्नीकः अस्ति तत्र आश्रयत्रयं यत्र बहुपत्नीकः अस्ति तत्र अत्र अनेके आश्रयाः वर्तन्ते। तर्हि किं द्वित्वं लक्षणीयं वा बहुत्वं लक्षणीयं वा किं लक्षणीयं त्रित्वं लक्षणीयं वा किं लक्षणीयम् इति विनिगमकं न लभ्यते। द्वित्वम् इत्येव वक्तुं न शक्यते। यतोहि सर्वेषां पुरुषाणां कृते यजेत स्वर्गकामः इति तु वाक्यं समानम्। अतः अत्र द्वित्वमेव लक्षयितुं शक्यते इति विनिगमकं नास्ति। अन्यथापि त्रित्वं कदाचित् भवति कदाचित् बहुत्वं भवति इति अनुपपत्तिरस्ति। अतः द्वित्व स्वीक्रियते चेत् पुरुषभेदेन पुनः तत्र बोधोऽपि भिद्येत। अतः द्वित्वं लक्षयितुमेव न शक्यते। द्वित्वलक्षणायां प्रमाणं किञ्चित् नास्ति इत्येवम्। इदमपि अन्यत् चिन्तयितुं शक्यते। तदेव अग्रे उच्यते आख्यातेनैव लाघवात् कर्तृत्वेन कर्तृत्वं लक्ष्यते। लाघवात् इत्यस्य कः अर्थः इदमेव वक्तव्यमासीत्।
एकत्वमिति शक्यार्थः। लक्ष्यार्थः स्वीक्रियते चेत् कः लक्ष्यार्थो ग्राह्यः, द्वित्वं वा त्रित्वं वा बहुत्वं वा इति तु वक्तुं न शक्यते इति स्थितिरस्ति इति एकः अंशः। द्वितीयः अंशः, तं शक्यार्थं तथैव स्थापयामः, कर्ता इत्यर्थः नोपपद्यते। यत्र आश्रयानेकत्वग्राहकं प्रमाणान्तरमस्ति तत्र एकत्व आश्रयः कर्ता, एकः कर्ता इति तु नोपपद्यते इत्येवमस्ति। कर्ता शक्यार्थः नास्ति, कर्ता लक्ष्यार्थः एव अस्ति। अतः पुनः कर्तर्यपि लक्षण, एकवचनस्य द्वित्वादिष्वपि लक्षण इत्येवं किञ्चित् स्वीक्रियते चेत् नाम कः अभिप्रायः, तत्र द्वित्वं बहुत्वम् त्रित्वम् इत्येवं विनिगमकं किञ्चित् नास्ति इत्युक्तं, तर्हि एकत्वातिरिक्तसङ्ख्या एव लक्ष्यताम्। इदानीं यत्र द्विपत्नीकस्थले एकत्वातिरिक्तसङ्ख्या अस्ति, बहुपत्नीकस्थलेपि एकत्वातिरिक्तसङ्ख्या अस्ति, एकपत्नीकस्थलेपि एकत्वातिरिक्तसङ्ख्या अस्ति। एकत्वातिरिक्तसङ्ख्या का, यत्र यद्युज्यते तत्र तत् इत्येवं यदि उक्त्वा एकवचनस्यैव लक्षणा इति यदि समर्थ्यते, एकत्वातिरिक्तसङ्ख्या इत्येवम् उक्त्वा कथञ्चित् समर्थ्यते चेत् उक्तं लाघवात्। एकत्वातिरिक्तसङ्ख्या निर्विशेषं न सामान्यमिति इति न्यायेन तत्र पुरुषभेदेन विशेषः भिद्यते इति वक्तव्यं, बोधो भिद्यते इति वक्तव्यं, सः श्रमः अस्ति। किञ्च कर्तर्यपि लक्षणा अस्ति, अनन्तरम् एकवचनस्यापि द्वित्वादिषु एकत्वातिरिक्तसङ्ख्यायां लक्षणा अस्ति, तर्हि पुनः श्रमः भवति। तदपेक्षया कर्ता लक्ष्यते एव, कर्तारम् अलक्ष्ययित्वा कर्तृत्वं लक्ष्यतां, तेनापि एकत्वोपपादनं कर्तुं शक्यते इत्यभिप्रायः। अतः लाघवात् इत्येवम् उक्तं, कर्तृत्वत्वेन कर्तृत्वं लक्ष्यते न तदाश्रयोऽपि, कर्तुः तत्र लक्षणा नास्ति। किमर्थं, तस्य अर्थादेव बोधोत्पत्तेः। कर्तृत्वं लक्षितं चेत् कर्ता अर्थादेव बुध्यते, अतः तत्र श्रमः नास्ति इत्येवं। कर्तृत्वत्वेन कर्तृत्वबोधः क्वचित् दृष्टो वा, यदि क्वचित् दृष्टश्चेत् तत् स्वीकर्तुं शक्यते इति चेत् तत्र उच्यते, इष्यते च कर्तृत्वत्वादिना कर्तृत्वबोधस्तृतीयादौ। तृतीयायाः विभक्तेः कर्तृत्वमर्थः, तर्हि तत्र कर्तृत्वं कथं बुध्यते, कर्तृत्वत्वेन कर्तृत्वं बुध्यते, तद्वत् अत्रापि। परन्तु ईषद्वैलक्षण्यमस्ति, सः परं शक्त्या तत्र, अत्र तु लक्षणया इत्येतावान् भेदः। कर्तृत्वत्वेन कर्तृत्वं शक्त्या तृतीयास्थले बुध्यते, अत्र तु लक्षणया बुध्यते इति वैलक्षण्यं तु अस्ति, परन्तु कर्तृत्वत्वेन कर्तृत्वबोधः अस्ति एव, अनुपपत्तिर् नास्ति इत्येवं। तत्रैव च साक्षात् सम्बन्धेन एकत्वान्वयः न त्वाश्रये तस्य द्वित्वात्। तत्रैव नाम कर्तृत्वे एव एकत्वस्य अन्वयः साक्षात् सम्बन्धेन, आश्रये अन्वयो नास्ति, कर्तरि अन्वयो नास्ति, यतोहि कर्ता तत्र उभौ कर्तारौ वर्तेते इति कृत्वा, अतः तस्य द्वित्वात्, द्वित्वमित्युपलक्षणम् अनेकत्वादित्यर्थः। अतः आश्रये एकत्वसङ्ख्यान्वयो नास्ति, कर्तृत्वे एव एकत्वसङ्ख्यान्वयः। इदं सामान्यतः उक्तं, वस्तुतः एकत्वं कृतौ एव अन्वेति, कर्तृत्वं द्वारीकृत्य कृतौ अन्वेति। अन्यत्र तावत् कर्तारं द्वारीकृत्य कृतौ अन्वेति, रामः ग्रामं गच्छति इत्यस्मिन् स्थले, यजेत स्वर्गकामः इत्यस्मिन् स्थले तु कर्तृत्वं द्वारीकृत्य अन्वेति इत्येवम् अस्ति वैलक्षण्यम् इति यत्र दृष्टमस्ति। तदुत्तरकाले व्याख्यानमस्ति, तदग्रिमकक्षायां पश्यामः। नमस्कारः।